ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन् तोष्टुयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अधिकथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते आत्मनेपदप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 14 पाठः गतपाठः प्रवृत्तः। अत्र सर्वादौ अस्माभिः अनोरकर्मकात् इति सूत्रे दलकृत्यं दृष्टम्। अकर्मकात् किम् उक्तम् अनुवदति, तत्र अनु उपसर्गपूर्वकात् वदधातोः अकर्मकत्वं नास्ति, सकर्मकत्वमस्ति, अतः आत्मनेपदमपि न भवति। तत्रैव दलकृत्यान्तरं दृष्टं, दलप्रयोजनान्तरं दृष्टं। व्यक्तवाचां किम् अनुवदति वीणा इति। ततः अग्रे सूत्रं पठितं विभाषा विप्रलापे इति। सूत्रस्य अर्थः तत्र दृष्टः यत् विरुद्धोक्तिरूपे व्यक्तवाचां समुच्चारणे उक्तं वा स्यात्। विप्रवदन्ते विप्रवदन्ति वा वैद्याः इति अत्र उदाहरणं दृष्टं। सर्वेषु लकारेषु च रूपाणि उक्तानि। ततः सूत्रं पठितम् अवाक्रः। तत्र अवोपसर्गपूर्वकात् गृ इति तौदादिकात् परतः आत्मनेपदप्रत्ययः भवति। अवगिरते इत्यादीनि रूपाणि तत्र साधितानि। ततः गृणातिस्त्वपूर्वो न प्रयुज्यते एव इति भाष्यम् इति, नाम श्नाविकरणः गृ अत्र न स्वीक्रियते इति तत्र उक्तम्। ततः अग्रे सूत्रं पठितं समः प्रतिज्ञाने इति। सम एतस्मात् परतः गृधातोः प्रतिज्ञानार्थे आत्मनेपदप्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। उदाहरणं शब्दं नित्यं सङ्गिरते इत्येकम् इति एकमेव उदाहरणमत्र भवति। तस्य अर्थः दृष्टः प्रतिजानीते इति। ततः अत्र पदप्रयोजनं दृष्टं सकर्मकात् किं बाष्पमुच्चरति उपरिष्टात् गच्छति इत्यर्थः। तत्र धातोः अर्थान्तरे वृत्तेः इत्यादिभिः कारणैः अत्र अस्य सकर्मकत्वं भवति। धर्मम् उच्चरते इत्यत्र सकर्मकत्वं भवति। बाष्पमुच्चरति इत्यत्र तु अकर्मकत्वं भवति। उपरिष्टात् गच्छति इत्यर्थः इत्युक्तम्। अस्तु, तदनन्तरं समस्तृतीयायुक्तात् इति सूत्रं पठितम्। तृतीयायुक्तपदसमविहारे समुपसर्गपूर्वकात् चरधातोः आत्मनेपदं भवति। रथेन सञ्चरते इति तत्र पठितम्। ततः दाणश्च साचे चतुर्थ्यर्थे इति अग्रिमं सूत्रं पठितम्। अत्र
सूत्रार्थः दृष्टः सम्पूर्वात् दाणः तृतीयान्तेन युक्तात् उक्तं स्यात् अर्थात् आत्मनेपदं स्यात्। सा च तृतीया चेत् चतुर्थ्यर्थे, सा तृतीया चतुर्थ्यर्थे यदि भवति तर्हि दास्या संयच्छते। तत्र अशिष्टव्यवहारे दाणः प्रयोगे चतुर्थ्यर्थे तृतीया वाच्या इति वार्तिकम् अस्माभिः यत् पठितं तस्य वार्तिकस्य अत्र सम्बन्धः सुष्ठुतया दृष्टः गते पाठे। सम्यक्। एतावान् विषयः पठितः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। दास्या संयच्छते इति अशिष्टव्यवहारे दाणः प्रयोगे चतुर्थ्यर्थे तृतीया वाच्या इति तृतीया, ननु रथेन समुदाचरते इत्यत्र समस्तृतीया युक्तात् इति पूर्वस्य न प्रवृत्तिः आङ्ः अव्यवहितत्वेन सम्पूर्वकत्वाभावात् तस्मादित्युत्तरस्य इति परिभाषया समः इति पञ्चम्याचरेः अव्यवहितपरत्वलाभात् तथा दास्यान् सम्प्रयच्छते इत्यत्रापि दास्याम् इति न स्यात्, तत्र दास्या इत्येव स्यात्, तत्र अनुस्वारः भ्रममूलकः। दास्या सम्प्रयच्छते इत्यत्रापि दाणश्च सा चेत् चतुर्थ्यर्थे इति कथं प्रवर्तेत प्रशब्देन व्यवधानादित्यत आह। सम्यक्। अयं कश्चन पूर्वपक्षः एतत् सूत्रद्वयविषयः समस्तृतीया युक्तात् दाणश्च सा चेत् चतुर्थ्यर्थे अत्र उपस्थितः वर्तते। नाम समुदाचरते, सम्प्रयच्छते इत्यादीनि अपि रूपाणि तत्र अपेक्षितानि। सम्यक्। एतदर्थं कः उपायः कर्तव्यः, परन्तु प्रकृते सम एतस्मात् परतः एकत्र आङ् इति पदेन व्यवधानं वर्तते, अपरत्र प्र इति पदेन अथवा प्रादिना व्यवधानं वर्तते। अतः कथं वा समुदाचरते, सम्प्रयच्छते इत्यादीनि रूपाणि स्युः इति कश्चन पूर्वपक्षः अस्माभिः गते पाठे सम्पादितः। अपि च इदमपि दृष्टं, इदमपि तत्र विचारितं यत् समुदाचरते, सम्प्रयच्छते इत्यादयः अपि प्रयोगाः आत्मनेपदप्रत्यययुक्ताः अपेक्षिताः वर्तन्ते। अतः कथं वा अत्र आत्मनेपदविधानम् आभ्यां सूत्राभ्यां समस्तृतीया युक्तात् दाणश्च सा चेत् चतुर्थ्यर्थे इत्याभ्यां कर्तुं शक्येत इति तत्र एतावान् पूर्वपक्षः अस्माभिः गते पाठे पठितः। किञ्च एतावान् व्याख्यागतः भागः गते पाठे अस्माभिः तत्र पठितः, विचारितः। अयम् अस्मत्क्रमे चतुर्दशः पाठः आत्मनेपदप्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे आत्मनेपदप्रकरणस्यास्य तत्र पञ्चदशः पाठः आरब्धो भवति। अन्ते आत्मनेपदप्रकरणमिदं पञ्चदशश्च पाठः आरब्धः भवति। अस्तु, एवं तर्हि पूर्वपक्षः अपि अस्माभिः इतोपि ज्ञातः, नाम इतोपि सकृत् श्रुतः प्रकृते। तस्य परिहारः व्याख्याता कथयति। पूर्वसूत्रे सम इति षष्ठी इति मूले उच्यते खलु, पूर्वसूत्रे समः इति षष्ठी। पूर्वसूत्रे नाम अव्यवहितं प्राक्तनं सूत्रं, नाम दाणश्च सा चेत् चतुर्थ्यर्थे इत्यस्य सूत्रस्य अव्यवहितं प्राक्तनं यत् सूत्रं समस्तृतीया युक्तात्, तत्र पूर्वं यदस्माभिः उक्तं यत् पञ्चमी अस्ति इति तत्तु सामान्येन उक्तं, परन्तु तथा नास्ति। तत्र षष्ठी विभक्तिः अस्ति। षष्ठी विभक्तिः तत्र व्याख्येया, समस्तृतीया युक्तात्
तेन किं व्याख्याता कथयति तथा च षष्ठ्या पौर्वापर्यमेव गम्यते इति। एवं खलु षष्ठी विभक्तेः प्रयोगद्वारा तत्र पौर्वापर्यं गतं भवति। एवं खलु नाम षष्ठ्याः प्रयोगद्वारा तत्र अव्यवहितपरत्वमेव चरधातोः सम् इति उपसर्गात् परतः अपेक्षितः इति नास्ति। एवं खलु तत्र नाम चरधातोः पूर्वम् अपेक्षितः व्यवहितो वा अव्यवहितो वा कः सम् इति उपसर्गः इति षष्ठी बलात् अत्र लभ्यते। सामान्यं पौर्वापर्यं लभ्यते, तत्र पञ्चम्याः श्रवणकारणात् तस्मादित्युत्तरस्य इति परिभाषायाः उपस्थित्या तत्र अव्यवहितत्वमेव सम् अपि च चर् इत्यनयोः भवेत् इति निर्बन्धो न भवति इति आशयः व्याख्यातुः पङ्क्तेः। तदेव कथयति न तु अव्यवहितत्वमिति भावः, अव्यवहितत्वमेव अपेक्षितमिति नास्ति इति। एवं खलु तेनेति मूले उक्तं खलु, मूले पश्यन्तु तेन नाम षष्ठ्या श्रयणेन इति कथयति व्याख्याता सूत्रद्वयमिति मूले उक्तं खलु सूत्रद्वयमिदं व्यवहितेऽपि प्रवर्तते इति। व्यवहिते सत्यपि प्रवर्तते संचर् अनयोः मध्ये अन्येन केनचन व्यवधानं कृतमस्ति चेदपि प्रवृत्तिः भविष्यति। यतः पञ्चमी विभक्तिः अधुना नास्ति, पञ्चमी विभक्तिः अधुना नाम लक्ष्यं दृष्ट्वा अत्र न कल्प्यमाना अस्ति तर्हि तस्मादित्युत्तरस्य इति परिभाषायाः उपस्थितिरपि अत्र न भवति इति भावः। सम्यक् ततः कथयति अग्रे व्याख्याता समस्तृतीया युक्तादिति पूर्वसूत्रस्थस्य षष्ठ्यन्तस्यैव दाणश्च सा चेत् चतुर्थ्यर्थे इति सूत्रेऽपि अनुवृत्तेरिति भावः। तदेव अत्रापि अनुवर्तते। अस्तु अग्रे तु अग्रिमं सूत्रमस्ति, परन्तु प्रकृते समुदाचरते सम्प्रयच्छते इति यद् रूपद्वयं लब्धं वर्तते पुनः एतस्यापि रूपाणि वयं सर्वेषु लकारेषु वदेम। तत्र लटि समुदाचरते समुदाचरेते समुदाचरन्ते समुदाचरसे समुदाचरेथे समुदाचरध्वे समुदाचरे समुदाचरावहे समुदाचरामहे लिटि समुदाचेरे समुदाचेराते समुदाचेरिरे समुदाचेरिषे समुदाचेराथे समुदाचेरिध्वे समुदाचेरे समुदाचेरिवहे समुदाचेरिमहे। ततः लुटि समुदाचरिता समुदाचरितारौ समुदाचरितारः समुदाचरितासे समुदाचरितासाथे समुदाचरिताध्वे समुदाचरिताहे समुदाचरितास्वहे समुदाचरितास्महे। लृटि समुदाचरिष्यते समुदाचरिष्येते समुदाचरिष्यन्ते समुदाचरिष्यसे समुदाचरिष्येथे समुदाचरिष्यध्वे समुदाचरिष्ये समुदाचरिष्यावहे समुदाचरिष्यामहे। लोटि समुदाचरतां समुदाचरेतां समुदाचरन्तां समुदाचरस्व समुदाचरेथां समुदाचरध्वं समुदाचरै समुदाचरावहै समुदाचरामहै। लङि समुदाचरता समुदाचरेतां समुदाचरन्त समुदाचरथाः समुदाचरेथां समुदाचरध्वं समुदाचरे समुदाचरावहि समुदाचरामहि। विधिलिङ्गि समुदाचरेता समुदाचरेयातां
रन् समुदाचरेथाः समुदाचरेयाथां समुदाचरेध्वं समुदाचरेया समुदाचरे वहि समुदाचरेमहि आशीर्लिङ्गे समुदाचरिषीष्ट समुदाचरिषीयास्तां समुदाचरिषीरन् समुदाचरिषीष्ठाः समुदाचरिषीयास्तां समुदाचरिषीध्वं समुदाचरिषीय समुदाचरिषी वहि समुदाचरिषीमहि ततः लुङि समुदाचरिष्ठ समुदाचरिषातां समुदाचरिषत समुदाचरिष्ठाः समुदाचरिषातां समुदाचरिध्वं समुदाचरिषि समुदाचरिष्वहि समुदाचरिष्महि लृटि समुदाचरिष्यत समुदाचरिष्येतां समुदाचरिष्यन्त समुदाचरिष्यथाः समुदाचरिष्येतां समुदाचरिष्यध्वं समुदाचरिष्ये समुदाचरिष्या वहि समुदाचरिष्यामहि इमानि रूपाणि भवन्ति दास्य सम्प्रयच्छति तत्र प्र इति एतस्य व्यवधानेन सत्यपि आत्मनेपदं दाणश्च सा चेत् चतुर्थर्थे इत्यनेन भवत्येव अतः सम्प्रयच्छते इत्यादीन्यपि उदाहरणानि भवन्त्येव इति तानि अपि कथयामः लटि सम्प्रयच्छते सम्प्रयच्छेते सम्प्रयच्छन्ते सम्प्रयच्छसे सम्प्रयच्छेथे सम्प्रयच्छध्वे सम्प्रयच्छे सम्प्रयच्छावहे सम्प्रयच्छामहे लिटि सम्प्रददे सम्प्रददाते सम्प्रददिर् सम्प्रददिशे सम्प्रददाथे सम्प्रददिध्वे सम्प्रददे सम्प्रददिवहे सम्प्रददिमहे लुटि सम्प्रदाता सम्प्रदातारौ सम्प्रदातारः सम्प्रदातासे सम्प्रदातासाथे सम्प्रदाताध्वे सम्प्रदाताहे सम्प्रदातास्वहे सम्प्रदातास्महे लृटि सम्प्रदास्यते सम्प्रदास्येते सम्प्रदास्यन्ते सम्प्रदास्यसे सम्प्रदास्येथे सम्प्रदास्यध्वे सम्प्रदास्ये सम्प्रदास्यावहे सम्प्रदास्यामहे लोटि सम्प्रयच्छतात् सम्प्रयच्छे क्षन्तव्यः तत्र सम्प्रदास्यति लृट् सम्पन्नः खलु लुटि अधुना सम्प्रयच्छतां सम्प्रयच्छेतां सम्प्रयच्छन्तां सम्प्रयच्छस्व सम्प्रयच्छेतां सम्प्रयच्छध्वं सम्प्रयच्छै सम्प्रयच्छावहै सम्प्रयच्छामहि लङि सम्प्रायच्छता सम्प्रायच्छेतां सम्प्रायच्छन्त सम्प्रायच्छथाः सम्प्रायच्छेतां सम्प्रायच्छध्वं सम्प्रायच्छे सम्प्रायच्छावहि सम्प्रायच्छामहि विधिनि सम्प्रयच्छेता सम्प्रयच्छेयातां सम्प्रयच्छेरन् सम्प्रयच्छेथाः सम्प्रयच्छेयातां सम्प्रयच्छेध्वं सम्प्रयच्छेया सम्प्रयच्छेवहि सम्प्रयच्छेमहि ततः अग्रे लुङ्लकारः नैव आशीलिङ्लकारे वदामः सम्प्रदासीष्ठ सम्प्रदासीयास्तां सम्प्रदासीर्न् सम्प्रदासीष्ठाः सम्प्रदासीयास्तां सम्प्रदासीध्वं सम्प्रदासीय सम्प्रदासीवहि सम्प्रदासीमहि ततः लुङि सम्प्रादिष्ट सम्प्रादिषातां सम्प्रादिशत सम्प्रादिष्ठाः सम्प्रादिशातां सम्प्रादिध्वं सम्प्रादिशि सम्प्रादिष्वहि सम्प्रादिष्महि ततः लृङि सम्प्रादास्यता सम्प्रादास्येतां सम्प्रादास्यन्त सम्प्रादास्यथाः सम्प्रादास्येतां सम्प्रादास्यध्वं सम्प्रादास्ये सम्प्रादास्यावहि सम्प्रादास्यामहि इति इमानि अत्र रूपाणि भवन्ति अधुना वयम् अग्रिमं सूत्रं पठामः व्याख्याता इङ्गितं करोति उपाद्यमः मूले पश्यामश्चेत् उपाद्यमस्वकरणे इति सम्यक् उपात् इति पञ्चम्यन्तं यमः इत्यपि पञ्चम्यन्तं स्वकरणे इति
सप्तम्यन्तं भवति पदम्। अनुदात्तं यदात्मनेपदमित्यतः आत्मनेपदमित्यनुवर्तते इति कृत्वा व्याख्याता कथयति आत्मनेपदमिति शेषः। एवं खलु। नाम स्वकरणे अर्थे गम्यमाने उपसर्गपूर्वकात् यम् इति धातुः परतः भवति चेत् तस्य स्थाने तत्र न तस्मात् परतः आत्मनेपदप्रत्ययः भवति इति भावः। एवं खलु। भ्वादौ अयं धातुः अपरिवेषणार्थे अपि च उपरमार्थे अपि पठितः वर्तते। अस्तु। मूले कथयति अस्तु मूले अग्रिमां पङ्क्तिं प्रति व्याख्याता अवतरणिकां निबध्नन् अस्ति। अग्रिमां पङ्क्तिम् अधिकृत्य कथयति ननु स्वं वस्त्रम् उत्पादयति इत्यर्थे वस्त्रम् उपयच्छति इत्यत्र आत्मनेपदं स्यात्। स्वकरणे स्वकरणशब्दात् स्वस्मै उत्पादनं नाम करणम् इत्यपि अर्थः स्यात्। तथा चेत् आत्मनेपदं स्यात् इत्यतः आह स्वकरणं स्वीकार इति मूले पश्यन्तु। स्वकरणं स्वीकारः कथयति अस्वस्य सतः सत्त्वेन परिग्रहः स्वकरणशब्देन विवक्षितः इत्यर्थः। यथा च्विप्रत्ययपक्षे अभूततद्भावः भवति खलु तद्वत् अत्रापि अभूततद्भावः ग्राह्यः। एवं खलु। अस्वस्य सतः स्वत्वेन परिग्रहः इति। एवं खलु। अग्रे कथयति च्विप्रत्ययस्तु वैकल्पिकः। नाम तर्हि एतादृशः विषयश्चेत् अभूततद्भावविषयश्चेत् तर्हि च्विप्रत्ययः कुतः स्वीकरणं न उपाद्यमस्वीकरणे इति खलु वक्तव्यं। कथयति सः च्विप्रत्ययस्तु वैकल्पिकः इति कथयति। कुतः समर्थानां प्रथमाद्वा इत्युक्तेः इति भाष्ये स्पष्टं। भाष्ये समर्थानां प्रथमाद्वा इति उक्तिं पुरस्कृत्य तत्र च्विप्रत्ययस्य विकल्पः उक्तः वर्तते। नाम समर्थानां प्रथमाद्वा इत्यतः वा इत्येतस्य तत्रापि सम्बन्धः वर्तते। तद्धितेषु अस्माभिः पठितमेव, परन्तु भाष्याभिप्रायम् अत्र स्मारयन् अस्ति ग्रन्थकारः। नाम च्विप्रत्ययाभावे अपि तत्र तदगतः अभूततद्भावार्थः शक्यः प्रयोक्तुम् इति उच्यमानम् अस्ति। एवं खलु। इदानीम् अत्र उदाहरणं पश्यामः। भार्याम् उपयच्छते इत्यस्ति। तत्र उपसर्गपूर्वकात् यम् इति धातुः भवति, ततः आत्मनेपदप्रत्ययो भवति। किञ्च तत्र इषुगमीयमान् छः एवं खलु। शितिप्रत्यये परतः नाम सार्वधातुलकारविषय एव अयं छत्वं भवति। मकारस्य छत्वं भवति। तुग्रूपः चकारश्च श्रूयते सम्यक्। अतः लटि उपयच्छते इत्यादीनि रूपाणि भविष्यन्ति। व्याख्याता अत्र कथयति अन्यदीयां कन्यां भार्यात्वेन परिगृह्णाति इत्यर्थः। सा तस्य स्वीया नासीत् एतावता, परन्तु संस्कारादिकं विधाय नाम विवाहसंस्कारादिना तां स्वीयां करोति, स्वीयां भार्यां करोति इति भावः। भार्यात्वेन स्वीकरोति इति भावः। रूपाणि वदामः।
उपयच्छते उपयच्छेते उपयच्छन्ते उपयच्छसे उपयच्छेथे उपयच्छध्वे उपयच्छे उपयच्छावहे उपयच्छामहे। सार्वधातुलकारे छत्वं नान्यत्र। अतः लिटि उपयेमे उपयेमाते उपयेमिरे उपयेमिषे उपयेमाथे उपयेमिढ्वे उपयेमे उपयेमिवहे उपयेमिमहे। ततः अग्रे लुटि उपयन्ता उपयन्तारौ उपयन्तारः उपयन्तासे उपयन्तासाथे उपयन्ताध्वे उपयन्ताहे उपयन्तास्वहे उपयन्तास्महे। लृटि उपयंस्यते उपयंसेते उपयंस्यन्ते उपयंससे उपयंसेथे उपयंस्यध्वे उपयंसे उपयंस्यावहे उपयंस्यामहे। लोटि उपयच्छताम् उपयच्छेताम् उपयच्छन्ताम् उपयच्छस्व उपयच्छेथाम् उपयच्छध्वम् उपयच्छै उपयच्छावहै उपयच्छामहै। लङि उपायच्छत उपायच्छेताम् उपायच्छन्त उपायच्छथाः उपायच्छेथाम् उपायच्छध्वम् उपायच्छे उपायच्छावहि उपायच्छामहै। विधिलिङि उपयच्छेत उपयच्छेयाताम् उपयच्छेरन् उपयच्छेथाः उपयच्छेयाथाम् उपयच्छेध्वम् उपयच्छेय उपयच्छेवहि उपयच्छेमहि। लुङि उपयंसीष्ट उपयंसीयास्ताम् उपयंसीरन् उपयंसीष्ठाः क्षन्तव्य आशिलिङि उपयंसीष्ट उपयंसीयास्ताम् उपयंसीयास्ताम् उपयंसीरन् उपयंसीष्ठाः उपयंसीयास्थाम् उपयंसीढ्वम् उपयंसीय उपयंसीवहि उपयंसीमहि। लङि उपायंस्त एवं खलु उपायंस्त लङि न लुङि लुङि रूपाणि अनिट् भवति खलु अयं धातुः अनिडपि अस्ति एकत्र सेडपि अस्ति। उपायंस्त उपायंसाताम् उपायंसत उपायंस्थाः उपायंसाथाम् उपायंस्त्वम् उपायंसे नैव उपायंसि उपायंस्वहि उपायंस्महि इति स्युः। प्रक्रियागतदोषः यदि स्यात् तर्हि परिष्करणीयः भवद्भिः। लृङि उपायंस्त उपायंस्यत उपायंस्येताम् उपायंस्यन्त उपायंस्यथाः उपायंस्येथाम् उपायंस्यध्वम् उपायंस्ये उपायंस्यावहि उपायंस्यामहि। लुङि कश्चन विशेषः अर्थः विशिष्टं विधानम् अग्रे उच्यमानं वर्तते। तत्र विकल्पेन रूपाणि भविष्यन्ति। सत्यं सत्यं पठामः आदौ तदेव। सूत्रं वर्तते विभाषोपयमने एतेन लुङि इदमित्थन्तया रूपाणि सम्यक्तया ज्ञातानि भविष्यन्ति। अस्तु विभाषा इति प्रथमान्तं पदं भवति। उपयमने इति सप्तम्यन्तं च पदं भवति। नाम इदं प्रथमाध्यायस्थमेव परन्तु द्वितीयपादस्य अतिदेशप्रकरणस्थस्य सूत्रमिदं भवति। समीचीनं। तत्र व्याख्याता कथयति यमो गन्धने इत्यतः यमः इति हनः सिच् इत्यतः सिच् इति असंयोगाल् इत्यतः किदिति च अनुवर्तते। तदा यमः सिच् किद्वा स्याद्विवाहे इति मूले पश्यन्तु सूत्रार्थं। यमः सिच् नाम यमः परतः विहितः यः सिच् सः किद्वा स्यात् विकल्पेन किद् भवति विवाहे गम्यमाने। सम्यक् विवाहार्थे गम्यमाने इति कथयति व्याख्याता। उपयमशब्दः विवाहे वर्तते इत्यर्थः। रामः सीताम् उपायत इति भार्यात्वेन स्वीकृतवान् इत्यर्थः। कथयति सिचः कित्वपक्षे अनुदात्तोपदेश इति मकारलोपे ह्रस्वादङ्गादिशो लोपः खलु। कोऽर्थः उदवोढ इत्यर्थः। कथयति भार्यात्वेन
परिग्रहः उद्वाहः इति। उदावोढ नाम ऊढवान् इति भावः। एवं खलु। अतः उपायत उपायांस्त इति रूपद्वयमत्र भविष्यति। समीचीनम्। नाम अनुनासिकपक्षे उपायत, अनुनासिकलोपपक्षे नाम कित्वकारणात् अनुनासिकलोपपक्षे उपायत, कित्वाभावात् अनुनासिकलोपाभावपक्षे उपायंस्त इत्यादीनि रूपाणि भविष्यन्ति इति भावः। तर्हि अत्र तदेव नाम अनुनासिकलोपपक्षे सिचः अपि लोपः ह्रस्वादङ्गात् इत्यनेन भविष्यति इत्युक्तं खलु। अतः उपायत उपायेताम् उपायन्त उपायथाः उपायेथाम् उपायध्वम्। परन्तु अयं तत्र सत्यं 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 यतः एतस्मात् परतः एव खलु अडागमः भवति। अतः सम्यगेव उपायत उपायेताम् उपायन्त उपायथाः उपायेताम् उपायध्वम् उपाये उपायावहि उपायामहि। एवं खलु। ततः कित्वा भावपक्षे मकारलोपाभावे सति सिच् अपि श्रूयते। उपायंस्त उपायंसाताम् इत्यादीनि रूपाणि पूर्वम् उक्तानि एव। समीचीनम्। लृङि तु रूपाणि उक्तानि एव पूर्वम्। अस्तु, अधुना अग्रे कश्चन विचारः अत्र वर्तते। व्याख्याता कथयति गन्धने उपयमेत् इति। मूले पश्यन्तु। गन्धनाङ्गे उपयमे तु गन्धनाङ्गे एकारः वर्तते तत्र। अस्तु, गन्धनाङ्गे उपयमे तु पूर्वविप्रतिषेधः नित्यं कित्वम्। खलु विभाषोपयमने उपयमने विभाषा इत्युक्तं, परन्तु तत्र समीचीनतया यदि विवाहः न जायमानः स्यात्, हिंसापूर्वकतया विवाहः यदि जायमानः स्यात्, गन्धनं हिंसा इति पठितं खलु, तदेव कथयति व्याख्याता। हिंसापूर्वके विवाहे त्वित्यर्थः कथयति। राक्षसविवाहे त्विति यावत् राक्षसविवाहः कथं भवति इति कथयति अग्रे। हत्वा भित्त्वा च शीर्षाणि रुदतीं रुदतो हरेत् स राक्षसो विवाहः इति स्मृतेः। शीर्षाणि हत्वा भित्त्वा तदेव अनुचितं रक्तपातादिकं कृत्वा रुदतीम् अथवा रुदतः कश्चन हरेत्, हरणं कृत्वा पुनः विवाहं कुर्यात् चेत् सः विवाहः राक्षसः विवाहः इत्युच्यते। तर्हि कथयति गन्धनाङ्गे उपयमे तु पूर्वविप्रतिषेधः नित्यं कित्वं। कथयति नित्यं कित्वमिति केन यमो गन्धने इत्यत्रैव अतिदेशप्रकरणे अस्ति खलु सूत्रम् इति पूर्वसूत्रेण इति शेषः द्वितीयपादे। विभाषोपयमने इत्यतः प्राक्तनेन तत्र गन्धनार्थे गम्यमाने नित्यं कित्वं भवति इति भावः। कथयति अग्रे। यदि गन्धनाङ्गके अपि उपयमने परत्वादियं विभाषा स्यात् तर्हि एषा प्राप्तविभाषा स्यात्। का विभाषोपयमने। कथयति ततश्च न वेदि विभाषा इति भाष्ये अप्राप्तविभाषासु अस्याः परिगणनं विरुध्येत। अप्राप्तविभाषासु एषा परिगणिता वर्तते। का विभाषोपयमने। अतः पूर्वप्रतिषेधः आश्रयणीयम् इति भावः। पूर्वप्रतिषेधः इति आश्रयणीयः, तत्र इति अध्याहारः कर्तव्यः अथवा आश्रणीयः इत्यत्र विसर्गः वा योजनीयः अनुसारम् अपाकृत्य। भवतां टीकायां यदि सम्यक् अस्ति, भवतां प्रकाशने यदि सम्यक् अस्ति तर्हि चिन्ता नास्ति। एवं खलु इति कश्चन विशिष्टः विचारः अत्र वर्तते।
इदानीं वयमग्रिमं सूत्रं पठामः। व्याख्याता ज्ञाश्रु प्राग्वदिति इति कथयति। मूले पश्यामश्चेत् तत्र सूत्रं भवति ज्ञाश्रु समृदृशान् सनः इति। तत्र ज्ञाश्रु समृदृशान् इति षष्ठीविभक्तेः बहुवचनान्तं पदं भवति। सनः इति पञ्चम्यन्तं भवति, पञ्चमीविभक्तेः एकवचनान्तम्। अनुदात्तेत्यस्मात् सूत्रात्, अनुदात्तेत्यादिसूत्रात् आत्मनेपदमिति अनुवर्तते। तत्र ज्ञाश्च श्रुश्च स्मृच दृश्च एतेषाम् इतरेतरयोगद्वन्द्वः भवति। व्याख्याता कथयति प्राग्वदिति आत्मनेपदमित्यर्थः। तच्च अनुवृत्त्या लभ्यते इत्युक्तमेव। एवं खलु। क्रमशः उदाहरणानि अग्रे वक्ष्यति। ततः पूर्वं व्याख्याता कांश्चन विचारान् कथयन्नस्ति। तान् विचारान् पठामः। सूत्रसम्बद्धान् कथयति। यद्यपि अपह्नवेज्ञः अकर्मकाच्च सम्प्रतिभ्यामनाध्याने इति सूत्रैः अर्तिषु दृशिभ्यश्च इति वार्तिकेन च ज्ञादिभ्यः आत्मनेपदे कृते, ज्ञादिभ्यः नाम अत्र सूत्रे ज्ञादिभ्यः ये पठिताः वर्तन्ते तेभ्यः आत्मनेपदं पूर्वं पठितैः त्रिभिः सूत्रैः अर्तिषु दृशिभ्यश्च इत्यनेन वार्तिकेन च आत्मनेपदे कृते पूर्ववत्सनः इत्यात्मनेपदं सिद्धं। नाम आत्मनेपदात् आत्मनेपदत्वे सति आत्मनेपदत्वात् सनि सति पूर्ववत्सनः इत्यनेन, पूर्ववत्सनः इति पठिष्यते, परन्तु सन्नन्तप्रकरणे तद्विषये अस्माभिः चर्चा कृता आसीत्। इत्यात्मनेपदं सिद्धं कथयति। तथापि अपह्नवाद्यभावेपि, अपह्नवादिषु अर्थेषु एव खलु अत्र परिगणितैः सूत्रैः वार्तिकेन वा तत्र आत्मनेपदप्रत्ययः विधीयते। यदा ते अर्थाः न सन्ति तदा अपि आत्मनेपदार्थं ज्ञाश्रूदृशीनाम् इह ग्रहणमिति मत्तोदाहरति। तदर्थम् अत्र ज्ञाश्रुसमृदृशान् ग्रहणं वर्तते। अतः सूत्रमिदं व्यर्थम् इति तु न चिन्तनीयं। यतोहि अपह्नवेज्ञः इत्यादिभिः अपह्नवादिषु अर्थेषु एव आत्मनेपदविधानं क्रियते। अत्र तु ते अर्थाः न सन्ति चेदपि सन्नन्तात् आत्मनेपदप्रत्यये एव भवतु इति तदर्थम् इदं सूत्रमत्र आरब्धम्। एवं खलु। ततः उदाह्रियते। धर्मं जिज्ञासते, ज्ञातुमिच्छति इत्यर्थः। कोऽर्थः? धर्मं ज्ञातुम् इच्छति इति अर्थः भवति। एवं खलु। ततः अत्र रूपाणि आदौ वदामः। लटि जिज्ञासते, जिज्ञासेते, अपि च सन्नन्ता प्रक्रिया अस्माकं स्पष्टा एव अस्ति। सनि परतः द्वित्वादिकार्यम् अभ्यासकार्यम् एतत् सर्वं वयं जानीमः। जिज्ञासा इति सन्नन्तः धातुः भवति। ततः एतेन सूत्रेण ज्ञाशुसमृदृशान् सनः इत्यनेन आत्मनेपदप्रत्ययविधानमेव भवति इति भावः। ततः अस्तु रूपाणि। जिज्ञासते, जिज्ञासेते, जिज्ञासन्ते, जिज्ञाससे, जिज्ञासेथे, जिज्ञासद्भे, जिज्ञासे, जिज्ञासा वहे, जिज्ञासा नहि।
लिटि तु आम् प्रत्ययः कृभ्वस्तिनां च अनुप्रयोगः। जिज्ञासाञ्चक्रे, जिज्ञासाञ्चक्रिरे, क्षन्तव्य, जिज्ञासाञ्चक्रे, जिज्ञासाञ्चक्राते, जिज्ञासाञ्चक्रिरे, जिज्ञासाञ्चक्रिषे, जिज्ञासाञ्चक्राथे, जिज्ञासाञ्चक्रिड्वे, जिज्ञासाञ्चक्रे, जिज्ञासाञ्चक्रिवहे, जिज्ञासाञ्चक्रिमहे। ततः भुवि लिटि जिज्ञासां बभूव, जिज्ञासां बभूवतुः, जिज्ञासां बभूवुः, जिज्ञासां बभूविथ, जिज्ञासां बभूवथुः, जिज्ञासां बभूव, जिज्ञासां बभूव, जिज्ञासां बभूविव, जिज्ञासां बभूविम। असि लिटि जिज्ञासामासा, जिज्ञासामासतुः, जिज्ञासामासुः, जिज्ञासामासिथ, जिज्ञासामासथुः, जिज्ञासामासा, जिज्ञासामासा, जिज्ञासामासिव, जिज्ञासामासिम। ततः लुटि जिज्ञासिता, जिज्ञासितारौ, जिज्ञासितारः, जिज्ञासितासे, जिज्ञासितासाथे, जिज्ञासिताद्वे, जिज्ञासिताहे, जिज्ञासितास्वहे, जिज्ञासितास्महे। लृटि जिज्ञासिष्यते, जिज्ञासिष्येते, जिज्ञासिष्यन्ते, जिज्ञासिष्यसे, जिज्ञासिष्येथे, जिज्ञासिष्यद्वे, जिज्ञासिष्ये, जिज्ञासिष्ये, जिज्ञासिष्यावहे, जिज्ञासिष्यामहे। लोटि जिज्ञासतां, जिज्ञासेतां, जिज्ञासन्तां, जिज्ञासस्व, जिज्ञासेथां, जिज्ञासध्वं, जिज्ञासै, जिज्ञासावहै, जिज्ञासामहै। लङि अजिज्ञासता, अजिज्ञासेताम्, अजिज्ञासन्ता, अजिज्ञासथाः, अजिज्ञासेथाम्, अजिज्ञासध्वम्, अजिज्ञासे, अजिज्ञासावहि, अजिज्ञासामहि। इति जिज्ञासेता, जिज्ञासेयातां, जिज्ञासेरन्, जिज्ञासेथाः, जिज्ञासेयाथां, जिज्ञासेध्वं, जिज्ञासेया, जिज्ञासेवहि, जिज्ञासेमहि। आशीर्लिङ् जिज्ञासिषीष्ठ, जिज्ञासिषीयास्तां, जिज्ञासिषीरन्, जिज्ञासिषीष्ठाः, जिज्ञासिषीयास्तां, जिज्ञासिषीध्वं, जिज्ञासिषीया, जिज्ञासिषीवहि, जिज्ञासिषीमहि। लुङि अजिज्ञासिष्ठ, अजिज्ञासिषाताम्, अजिज्ञासिषत, अजिज्ञासिष्ठाः, अजिज्ञासिषाथाम्, अजिज्ञासिध्वम्, अजिज्ञासिषि, अजिज्ञासिष्वहि, अजिज्ञासिष्महि। लृङि अजिज्ञास्यत, अजिज्ञास्येताम्, अजिज्ञास्यन्त। एकक्षणं तत्र लृटि तावत् जिज्ञासिष्यते, अजिज्ञासिष्यत, अजिज्ञासिष्येताम्, अजिज्ञासिष्यन्त, अजिज्ञासिष्यथाः, अजिज्ञासिष्येथाम्, अजिज्ञासिष्यध्वम्, अजिज्ञासिष्ये, अजिज्ञासिष्यावहि, अजिज्ञासिष्यामहि। इति इमानि रूपाणि भवन्ति। अग्रे व्याख्याता कथयति शुश्रूषते इति। मूले उक्तं खलु शुश्रूषते। तत्र कथयति अध्यङ्गमांसनेति दीर्घः नाम उकारस्य इति भावः। इको झलिति सनः कित्वं शुकः किरिति इण् निषेधः, इण् इट् न भवति इति भावः। अन्यथा गुणः आवादेशे सति शुश्रविषते इति किमपि अनिष्टं रूपं भवति स्म इति भावः। अस्तु, रूपाणि वदामः। लटि शुश्रूषते, शुश्रूषन्ते, शुश्रूषते, शुश्रूषेते, शुश्रूषन्ते, शुश्रूषसे, शुश्रूषेथे, शुश्रूषध्वे, शुश्रूषे, शुश्रूषावहे, शुश्रूषामहे। लिटि शुश्रूषाञ्चक्रे, शुश्रूषाञ्चक्राते, शुश्रूषाञ्चक्रिरे, शुश्रूषाञ्चक्रिषे, शुश्रूषाञ्चक्राथे, शुश्रूषाञ्चक्रिड्वे, शुश्रूषाञ्चक्रे, शुश्रूषाञ्चक्रिवहे, शुश्रूषाञ्चक्रिमहे। भुवि लिटि शुश्रूषां बभूव, शुश्रूषां बभूवतुः, शुश्रूषां बभूवुः, शुश्रूषां बभूविथ, शुश्रूषां बभूवथुः, शुश्रूषां बभूव, शुश्रूषां बभूव, शुश्रूषां बभूविव, शुश्रूषां बभूविम। असि लिटि
शुश्रूषामास शुश्रूषामासतुः शुश्रूषामासुः शुश्रूषामासिथ शुश्रूषामासथुः शुश्रूषामास शुश्रूषामास शुश्रूषामासिव शुश्रूषामासिम लुटि शुश्रूषिता शुश्रूषितारौ शुश्रूषितारः शुश्रूषितासे शुश्रूषितासाथे शुश्रूषिताध्वे शुश्रूषिताहे शुश्रूषितासाथे शुश्रूषितास्वहे शुश्रूषितास्महे लृडि शुश्रूषिष्यते शुश्रूषिष्येते शुश्रूषिष्यन्ते शुश्रूषिष्येथे शुश्रूषिष्येथे शुश्रूषिष्यध्वे शुश्रूषिष्ये शुश्रूषिष्यावहे शुश्रूषिष्यामहे इति लृटि अधुना लोटि वदामः शुश्रूषतां शुश्रूषेतां शुश्रूषन्तां शुश्रूषस्व शुश्रूषेतां शुश्रूषध्वं शुश्रूषै शुश्रूषावहै शुश्रूषामहै लङि अशुश्रूषत् नैव अशुश्रूषता शुश्रूषन्तव्यः अशुश्रूषेताम् अशुश्रूषन्त अशुश्रूषथाः अशुश्रूषेथाम् अशुश्रूषध्वम् अशुश्रूषे अशुश्रूषावहि अशुश्रूषामहि विधिनि शुश्रूषेत शुश्रूषेयातां शुश्रूषेरन् शुश्रूषेथाः शुश्रूषेयाथां शुश्रूषेध्वम् शुश्रूषेया शुश्रूषेवहि शुश्रूषेमहि आशीर्लिङ्गि शुश्रूषिषीष्ट शुश्रूषिषीयास्तां शुश्रूषिषीरन् शुश्रूषिषीष्ठाः शुश्रूषिषीयास्थां शुश्रूषिषीध्वं शुश्रूषिषीय शुश्रूषिषीवहि शुश्रूषिषीमहि लुङि अशुश्रूषिष्ट अशुश्रूषिषाताम् अशुश्रूषिषत अशुश्रूषिष्ठाः अशुश्रूषिषाथाम् अशुश्रूषिध्वम् अशुश्रूषिषि अशुश्रूषिष्वहि अशुश्रूषिष्महि लृङि अशुश्रूषिष्यत अशुश्रूषिष्येताम् अशुश्रूषिष्यन्त अशुश्रूषिष्यथाः अशुश्रूषिष्येथाम् अशुश्रूषिष्यध्वम् अशुश्रूषिष्ये अशुश्रूषिष्यावहि अशुश्रूषिष्यामहि सम्यक् अग्रे कथयति सुस्मूर्षते इति स्मर्तुम् इच्छति एवं खलु व्याख्याता कथयति स्मृधातोः सनि अध्यनगमामिति दीर्घे उदोष्ठ्यपूर्वस्य इत्युत्वे रपरत्वे हलिति दीर्घः इति सर्वमपि पूर्वं पठितमस्ति अस्माभिः नाम प्रक्रियाक्रमः अयं पठितः अस्ति रूपाणि वदामः लटि सुस्मूर्षते सुस्मूर्षेते सुस्मूर्षन्ते सुस्मूर्षसे सुस्मूर्षेथे सुस्मूर्षध्वे सुस्मूर्षे सुस्मूर्षावहे सुस्मूर्षामहे खलु लिटि क्रीं लिटि सुस्मूर्षाञ्चक्रे सुस्मूर्षाञ्चक्राते सुस्मूर्षाञ्चक्रिरे सुस्मूर्षाञ्चकृषे सुस्मूर्षाञ्चक्राथे सुस्मूर्षाञ्चक्रिड्वे सुस्मूर्षाञ्चक्रे सुस्मूर्षाञ्चक्रिवहे सुस्मूर्षाञ्चक्रिमहे भूलिटि सुस्मूर्षां बभूव सुस्मूर्षां बभूवतुः सुस्मूर्षां बभूवुः सुस्मूर्षां बभूविथ सुस्मूर्षां बभूवथुः सुस्मूर्षां बभूव सुस्मूर्षां बभूव सुस्मूर्षां बभूविव सुस्मूर्षां बभूविम असिलिटि सुस्मूर्षामास सुस्मूर्षामासतुः सुस्मूर्षामासुः सुस्मूर्षामासिथ सुस्मूर्षामासथुः सुस्मूर्षामास सुस्मूर्षामास सुस्मूर्षामासिव सुस्मूर्षामासिम लुटि सुस्मूर्षिता सुस्मूर्षितारौ सुस्मूर्षितारः सुस्मूर्षितासे सुस्मूर्षितासाथे सुस्मूर्षिताध्वे सुस्मूर्षिताहे सुस्मूर्षितास्वहे सुस्मूर्षितास्महे लृटि सुस्मूर्षिष्यते सुस्मूर्षिष्येते सुस्मूर्षिष्यन्ते सुस्मूर्षिष्यसे सुस्मूर्षिष्येथे सुस्मूर्षिष्यध्वे सुस्मूर्षिष्ये सुस्मूर्षिष्यावहे सुस्मूर्षिष्यामहे लोटि सुस्मूर्षतां सुस्मूर्षेतां सुस्मूर्षन्तां सुस्मूर्षस्व सुस्मूर्षेथां सुस्मूर्षध्वं सुस्मूर्षै सुस्मूर्षावहै सुस्मूर्षामहै लङि असुस्मूर्षत असूष्मूर्षेताम् असूष्मूर्षन्त
असुस्मूर्षथाः असुस्मूर्षेथाम् असुस्मूर्षध्वम् असुस्मूर्षे असुस्मूर्षावहि असुस्मूर्षामहि विधिलिङ्गि सुस्मूर्षेता सुस्मूर्षेयातां सुस्मूर्षेरन् सुस्मूर्षेथाः सुस्मूर्षेयाथां सुस्मूर्षेध्वम् सुस्मूर्षेया सुस्मूर्षेवहि सुस्मूर्षेमहि लुङि सुस्मूर्षिषीष्ट सुस्मूर्षिषीयास्तां सुस्मूर्षिषीरन् सुस्मूर्षिषीष्ठाः सुस्मूर्षिषीयास्थां सुस्मूर्षिषीढ्वम् सुस्मूर्षिषीय सुस्मूर्षिषीवहि सुस्मूर्षिषीमहि ततः लुङि असुस्मूर्षिष्ट असुस्मूर्षिषाताम् असुस्मूर्षिषत असुस्मूर्षिष्ठाः असुस्मूर्षिषाथाम् असुस्मूर्षिढ्वम् असुस्मूर्षिषि असुस्मूर्षिष्वहि असुस्मूर्षिष्महि ततः लृङि असुस्मूर्षिष्यत असुस्मूर्षिष्येताम् असुस्मूर्षिष्यन्त असुस्मूर्षिष्यथाः असुस्मूर्षिष्येथाम् असुस्मूर्षिष्यध्वम् असुस्मूर्षिष्ये असुस्मूर्षिष्यावहि असुस्मूर्षिष्यामहि समीचीनं ततः अग्रे दृशधातोः सम्बद्धं क्रियापदम् उक्तं वर्तते सन्नन्तं दिदृक्षते इति एवं खलु तत्र व्याख्यातः किमपि न उक्तमस्ति तदेव अभ्यासकार्यादिकं कृत्वा दृशधातोः सकारस्य च व्रश् इत्यादिना षत्वं षडोः इत्यनेन कत्वम् आदेशप्रत्ययेन षत्वं दिदृक्षा इति सन्नन्तः धातुः भवति एतेन सूत्रेण ज्ञाशु दृशान् सनः इत्यनेन आत्मनेपदे सति तत्र लटि दिदृक्षते दिदृक्षेते दिदृक्षन्ते दिदृक्षसे दिदृक्षेथे दिदृक्षध्वे दिदृक्षे दिदृक्षावहे दिदृक्षामहे लृटि क्षन्तव्य लिटि तत्रापि क्री लिटि दिदृक्षाञ्चक्रे दिदृक्षाञ्चक्राते दिदृक्षाञ्चक्रिरे दिदृक्षाञ्चकृषे दिदृक्षाञ्चक्राथे दिदृक्षाञ्चकृध्वे दिदृक्षाञ्चक्रे दिदृक्षाञ्चक्रिवहे दिदृक्षाञ्चक्रिमहे लिटि भुवि लिटि दिदृक्षां बभूव दिदृक्षां बभूवतुः दिदृक्षां बभूवुः दिदृक्षां बभूविथ दिदृक्षां बभूवथुः दिदृक्षां बभूव दिदृक्षां बभूव दिदृक्षां बभूविव दिदृक्षां बभूविम असिरिटि दिदृक्षामासा दिदृक्षामासतुः दिदृक्षामासुः दिदृक्षामासिथ दिदृक्षामासतुः दिदृक्षामास दिदृक्षामासा दिदृक्षामासिव दिदृक्षामासिम लुटि दिदृक्षिता दिदृक्षितारौ दिदृक्षितारः दिदृक्षितासे दिदृक्षितासाथे दिदृक्षिताध्वे दिदृक्षिताहे दिदृक्षितास्वहे दिदृक्षितास्महे लृटि दिदृक्षिष्यते दिदृक्षिष्येते दिदृक्षिष्यन्ते दिदृक्षिष्यसे दिदृक्षिष्येथे दिदृक्षिष्यध्वे दिदृक्षिष्ये दिदृक्षिष्यावहे दिदृक्षिष्यामहे लोटि दिदृक्षतां दिदृक्षेतां दिदृक्षन्तां दिदृक्षस्व दिदृक्षेथां दिदृक्षध्वं दिदृक्षै दिदृक्षावहै दिदृक्षामहै लङि अदिदृक्षता अदिदृक्षेताम् अदिदृक्षन्त अदिदृक्षथाः अदिदृक्षेथाम् अदिदृक्षध्वम् अदिदृक्षे अदिदृक्षावहि अदिदृक्षामहि विधिलिङि दिदृक्षेता दिदृक्षेयातां दिदृक्षेरन् दिदृक्षेथाः दिदृक्षेयाथां दिदृक्षेध्वम् दिदृक्षेया दिदृक्षेवहि दिदृक्षेमहि आशीर्लिङि दिदृक्षिषीष्ठ दिदृक्षिषीयास्तां दिदृक्षिषीरन् दिदृक्षिषीष्ठाः दिदृक्षिषीयास्थां दिदृक्षिषीढ्वम् दिदृक्षिषीया दिदृक्षिषीवहि दिदृक्षिषीमहि लुङि अधिदृक्षिष्ट अधिदृक्षिषाताम् अधिदृक्षिषत अधिदृक्षिष्ठाः अधिदृक्षिषाताम् अधिदृक्षिढ्वम् अधिदृक्षिषि अधिदृक्षिष्वहि अधिदृक्षिष्महि लृङि अधिदृक्षिष्यत
अदिदृक्षिष्येताम् अदिदृक्षिष्यन्त अदिदृक्षिष्यथाः अदिदृक्षिष्येताम् अदिदृक्षिष्यध्वम् अदिदृक्षिष्ये अदिदृक्षिष्यावहि अदिदृक्षिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। समीचीनं। ततः अग्रे धातुः भवति, क्षन्तव्यः, अग्रिमं सूत्रं भवति। अस्याः व्यवस्थायाः निषेधः अधुना उच्यते। अग्रे कस्याः व्यवस्थायाः? ज्ञार्तुन्दुरशान्सनः नानोर्ज्ञः इत्यस्य सूत्रं। तत्र न इति अव्ययम्, अनोः इति द्वितीयं पदं पञ्चम्यन्तं, ज्ञः इति पञ्चमीविभक्तेः एकवचनान्तं भवति। गतसूत्रात् सनः इत्यनुवर्तते। अनुदात्तङ्गितात्मनेपदम् इत्यतः आत्मनेपदम् इत्य च अनुवर्तते। आत्मनेपदम् इति च अनुवर्तते। व्याख्यातसूत्रार्थं कथयन्नस्ति अनुपूर्वात् ज्ञाधातोः सन्नन्तात् नात्मनेपदमिति अर्थः। गतसूत्रे ज्ञाधातुः परिगणितः खलु, अतः अनुपूर्वकः यदि सः धातुः तदा आत्मनेपदं न भवति इति उच्यते। पुत्रम् अनुजिज्ञासति इत्यादीन्येव अत्र रूपाणि भवन्ति इति भावः। कोऽर्थः? कथयति व्याख्याता अनुज्ञातुमिच्छति इत्यर्थः। एवं खलु? अतः आदौ अत्र रूपाणि वदामः, ततः परम् अत्र कः विचारः अस्ति तं विचारमपि द्रक्ष्यामः। लटि अनुजिज्ञासति, अनुजिज्ञासतः, अनुजिज्ञासन्ति, अनुजिज्ञाससि, अनुजिज्ञासथः, अनुजिज्ञासथ, अनुजिज्ञासामि, अनुजिज्ञासावः, अनुजिज्ञासामः। ततः लिटि क्रीङ्लिटि अनुजिज्ञासाञ्चकार, अनुजिज्ञासाञ्चक्रतुः, अनुजिज्ञासाञ्चक्रुः, अनुजिज्ञासाञ्चकर्थ, अनुजिज्ञासाञ्चक्रतुः, अनुजिज्ञासाञ्चक्र, अनुजिज्ञासाञ्चकार, अनुजिज्ञासाञ्चकृप, अनुजिज्ञासाञ्चक्रम। भुविलिटि अनुजिज्ञासां बभूव, अनुजिज्ञासां बभूवतुः, अनुजिज्ञासां बभूवुः, अनुजिज्ञासां बभूविध, अनुजिज्ञासां बभूवथुः, अनुजिज्ञासां बभूव, अनुजिज्ञासां बभूव, अनुजिज्ञासां बभूविव, अनुजिज्ञासां बभूविम। असिलिटि अनुजिज्ञासामास, अनुजिज्ञासामासतुः, अनुजिज्ञासामासुः, अनुजिज्ञासामासिथ, अनुजिज्ञासामासथुः, अनुजिज्ञासामास, अनुजिज्ञासामास, अनुजिज्ञासामासिव, अनुजिज्ञासामासिम। लुटि अनुजिज्ञासिता, अनुजिज्ञासितारु, अनुजिज्ञासितारः, अनुजिज्ञासितासि, अनुजिज्ञासितास्थः, अनुजिज्ञासितास्थ, अनुजिज्ञासितास्मि, अनुजिज्ञासितास्वः, अनुजिज्ञासितास्मः। लृटि अनुजिज्ञासयिष्यति, अनुजिज्ञासयिष्यतः, अनुजिज्ञासयिष्यन्ति, अनुजिज्ञासयिष्यसि, नैव अनुजिज्ञासिष्यति, अनुजिज्ञासिष्यतः, अनुजिज्ञासिष्यन्ति, अनुजिज्ञासिष्यसि, अनुजिज्ञासिष्यथः, अनुजिज्ञासिष्यथ, अनुजिज्ञासिष्यामि, अनुजिज्ञासिष्यावः, अनुजिज्ञासिष्यामः। लोटि अनुजिज्ञासतु, अनुजिज्ञासतात्, अनुजिज्ञासताम्, अनुजिज्ञासन्तु, अनुजिज्ञासतात्, अनुजिज्ञासतम्, अनुजिज्ञासत, अनुजिज्ञासानि, अनुजिज्ञासाव, अनुजिज्ञासाम। लङि अन्वजिज्ञासत, अन्वजिज्ञासेताम्, क्षन्तव्यम्, अन्वजिज्ञासत्, अन्वजिज्ञासताम्, अन्वजिज्ञासन्, अन्वजिज्ञासः, अन्वजिज्ञासतम्, अन्वजिज्ञासत, अन्वजिज्ञासम्, अन्वजिज्ञासाव, अन्वजिज्ञासाम। विधिलिङि अनुजिज्ञासेत्, अनुजिज्ञासेताम्, अनुजिज्ञासेयुः, अनुजिज्ञासेः, अनुजिज्ञासेतम्, अनुजिज्ञासेत, अनुजिज्ञासेयम्, अनुजिज्ञासेव, अनुजिज्ञासेम। सम्यक्। आशीर्लिङ्गः आरभ्य रूपाणि वयम् अग्रिमे पाठे वदिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंहर्यते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्
पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते आत्मनेपदप्रकरणस्य अस्माकं क्रमे एष 14 पाठः सम्पन्नताङ्गतः क्षन्तव्यः 15 पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।